नमो नमः। अथ षड्लिङ्गेषु अजन्त पुल्लिङ्गाः। अर्थवद् धातुर्प्रत्ययः प्रातिपदिकं धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात्। कृत्तद्धित समासाश्च कृत्तद्धितान्तौ समासाश्च तथा स्युः। सौजसमौच्छष्टाभ्यां विसंज्ञेभ्यां विसंगसिभ्यां विसंगसौ सुप सु औजस इति प्रथमा अम औत्सस इति द्वितीया टाभ्यां भिस इति तृतीयाङ्गेभ्यां भिस इति चतुर्थी ङसिभ्यां भिस इति पंचमी ङस ओसाम इति षष्ठी ङि ओसुप इति सप्तमी न्याप्रातिपदिकात् प्रत्ययः परश्च इत्यधिकृत्य निन्तादाबन्तात् प्रातिपदिकाच्च परेष्वादयः प्रत्ययाः स्युः। सुपः सुपस्त्रीणि त्रीणि वचनान्येकस्य एकवचन द्विवचन बहुवचन संज्ञानि स्युः। द्वैकयोर्द्विवचनैकवचने द्वैकत्वयोरेते स्तः। विरामोऽवसानं वर्णानां भावोऽवसान संज्ञा स्यात्। रुक्त विसर्गौ रामः स्वरूपाणाम् एकशेष एकविभक्तौ यानि स्वरूपाण्येव दृष्टानि तेषामेक एव शिष्यते। प्रथमयोः पूर्वसवर्णः अकः प्रथम द्वितीययोरचि पूर्वसवर्णदीर्घ एकादेशः स्यात् इति प्राप्ते। नादिचि आदिचिना पूर्वसवर्णदीर्घः वृद्धिरेचि रामौ बहुषु बहुवचनं बहुत्वविवक्षायां बहुवचनं स्यात्। चुटु प्रत्ययाद्यौ चुटु इतौ स्तः विभक्तिश्च सुप्तिङ्गौ विभक्तिसंज्ञौ स्तः नाविभक्तौ तुस्माः विभक्तिस्थास्ता वर्गसमानेतः इति सस्य नेत्वं रामाः। एकवचनं सम्बुद्धिः सम्बोधने प्रथमाया एकवचनं सम्बुद्धिसंज्ञं स्यात्। यस्मात् प्रत्यये विधिस्तदादि प्रत्ययङ्गं या प्रत्ययो यस्मात् क्रियते तदादि शब्दस्वरूपं तस्मिन् अङ्गं स्यात्। एङ्घरस्वात् सम्बुद्धेः एङ्गन्ताद् ह्रस्वान्तात् चाङ्गाद् लुप्यते सम्बुद्धेश्चेत् हे राम हे रामौ हे रामाः। अमि पूर्वः अकोम्यचि पूर्वरूपमेकादेशः स्यात्। हर अकोम्यचि पूर्वरूपमेकादेशः स्यात्। रामं रामौ लसक्वत्तद्धिते तद्धितवर्ज प्रत्ययाद्या लस्कावर्गा इतः स्युः। तस्माच्च सो नः पुंसि पूर्वसवर्णदीर्घात् परो यः सस्तस्य नः स्यात् पुंसि। अटकुपुआङ्गुनुम् अव्यवायेऽपि अटकावर्गः पावर्ग आङ्गनुम् एतैर्व्यस्तैर्यथा सम्भवं मिलितैश्च व्यवधानेऽपि रसाभ्यां परस्य नस्यडः समानपदे इति प्राप्ते। पदान्तस्य नस्यडो न रामान् टाङ्गसिंहसामिनात्स्याः अदन्ताट्टादीनामिनादयः स्युडत्वं रामेण। सुपि च ययादौ सुपि अतोङ्गस्य दीर्घः रामाभ्याम् अतोभिस ऐस अनेकार्थः सर्वस्य रामैः। ङेर्यः अतोङ्गात् परस्य ङेर्यादेशः स्थानिवदादेशो अनिलविधौ आदेशः स्थानिवत्स्यान् तु स्थानिलाश्रयविधौ इति स्थानिवत्वात् सुपि चेति दीर्घः रामाय रामाभ्यां बहुवचने झल्येत। जलादौ बहुवचने सुपितोङ्गस्यैकारः रामेभ्यः सुपिकं पचध्वम् वावसाने अवसाने झलांचरो वा रामात् रामाभ्यां रामेभ्यः रामस्य। ओसि च अतोङ्गस्यैकारः रामयोः हरस्वनद्यापो नुट ह्रस्वान्ता नद्यन्तादाबन्तात् चाङ्गात् परस्यामो नुडागमः। नामे अजन्ताङ्गस्य दीर्घः रामाणां रामे रामयोः सुपियत्वे कृते आदेश प्रत्ययोः इडकोभ्यां परस्या पदान्तस्य देशस्य प्रत्ययावयवश्च यासस्तस्य मूर्धन्यादेशः ऐषद्विवृतस्य सस्य तादृश एव सः रामेषु एवं कृष्णादयोप्यदन्ताः सर्वादीनि सर्वनामानि सर्वविश्व उभयडतरडतम अन्य अन्यतर इतरत्वत्वान्येम समसिम पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम सुमज्ञातिधनाख्यायाम अन्तरं बहिर्योगोपसंज्ञानयोः त्यदतद्यद एतद् इदम् अदस एक द्वि युष्मद् अस्मद् भवतु किम्। जसासि अदन्तात् सर्वनाम्नो जसासि स्यात् अनेकालत्वात् सर्वादेशा सर्वे सर्वनाम्नः स्मै अतः सर्वनाम्नो नेस्मै सर्वस्मै नसिनयोस्मात् स्मिनौ अतः सर्वनाम्न एतयोरेतौ स्तः सर्वस्मात् आमि सर्वनाम्नः सुड अवर्णान्तात् परस्य सर्वनाम्नो विहितस्यामासुडागमः एतु सत्त्वे सर्वेषां सर्वस्मिन् शेषं रामवत एवं विश्वादयोप्यदन्ताः उपशब्दो नित्यं द्विवचनान्तः उभौ उभाभ्याम् उभयोः तस्यैव पाठोपदर्थः उभय शब्दस्य द्विवचनं नास्ति। उभयः उभये उभयम् उभयान् उभयेन उभयैः उभयस्मै उभयेभ्यः उभयस्मात् उभयेभ्यः उभयस्य उभयेषाम्
उभयस्मिन् उभयेषु डतरडतमो प्रत्ययो प्रत्ययग्रहणे तदन्तग्रहणम् इति तदन्ताग्राह्याः नेम इत्यर्थे समाः सर्वपर्यायस्तुल्यपर्यायस्तु न यथा संख्यमनुदेशा समानामिति ज्ञापकात् पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम एतेषां व्यवस्थायाम संज्ञायां च सर्वनाम संज्ञागणसूत्रात् सर्वत्रया प्राप्ता साधशिवा स्यात् पूर्वे पूर्वाः असंज्ञायां किम् उत्तराः कुरवः स्वाभिधेयापेक्षावधिनियमो व्यवस्थायाम दक्षिणागाथकाः कुशलाः इत्यर्थः अंतरं बहिर्योगोपसंज्ञानयोः बाह्ये प्रधान्ये चार्थे अंतरशब्दस्य प्राप्ता संज्ञा जसिवा स्यात् अंतरे अंतरावागृहाः बाह्या इत्यर्थः अंतरे अंतरावासाटकाः परिधान्या इत्यर्थः पूर्वादिभ्यो नवभ्यो वा एभ्यो सिंहयोः यस्मादस्मिन् वा स्तः पूर्वस्मात् पूर्वात् पूर्वस्मिन् पूर्वे एवं परादीनां शिशं सर्ववत् प्रथमचरं तयालपार्थ कतिपय नेमाश्च एते जसि उक्त संज्ञावास्युः प्रथमे प्रथमातया प्रत्ययः द्वितीये द्वितीयाः शेषं रामवत नेमे नेमाः शेषं सर्ववत तृतीयस्य ङित्सु वा द्वितीयस्मै द्वितीयाय इत्यादि एवं तृतीया निर्जरः जराय जरसन्यतरस्याम अजादो विभक्तौ पदाङ्गाधिकारे तस्य च तदन्तस्य च निर्देश्यमानस्यादेशाः भवन्ति एकदेशे विकृतमन्यवत इति जरशब्दस्य जरस् निर्जरसौ निर्जरस् इत्यादि पक्षे हलादौ च रामवत विश्वपाः दीर्घाज्जसि च दीर्घाज्जसि इति च परे पूर्वसवर्ण दीर्घो न स्यात् विश्वपौ विश्वपः हे विश्वपाः विश्वपां विश्वपौ सुडनपुंसकस्य स्वादिपञ्चवचनानि सर्वनामस्थानसंज्ञानि सुरुक्लीबस्य स्वादिषु सर्वनामस्थाने कप प्रत्ययावधिषु स्वादिषु सर्वनामस्थानेषु पूर्वं पदं स्यात् यचिभं यादिष्वजादिषु च कप प्रत्ययावधिषु स्वादिषु सर्वनामस्थानेषु पूर्वं भासंज्ञं स्यात् आकडारादेका संज्ञा इति ऊर्ध्वं कडाराः कर्मधारय इत्यतः प्रागेकस्यैकैव संज्ञा गेयाय परानवकाशा च आतो धातोः आकारान्तो यो धातुस्तदन्तस्य भस्याङ्गस्य लोपः अलोऽन्त्यस्य विश्वपः विश्वपा विश्वपाभ्याम् इत्यादि एवं संखर्माधयः धातोः किं हाहान हरिः हरि जसि च ह्रस्वान्तस्याङ्गस्य गुणः हरयः हरस्वस्य गुणः संबुद्धौ हे हरे हरिं हरि हरिन शेषो घ्यसखि शेष इति अस्पष्टार्थं ह्रस्वो व्याविधूतौ तदन्तं सखिवर्जं घी संज्ञम् आङ्गो न स्त्रियां घेः परस्याङ्गो न स्याद् स्त्रियाम् आङ्गितिटा संज्ञा हरिणा हरिभ्यां हरिभिः घेरिङिति घीसङ्गस्य नितिसुपि गुणः हरैः हरिभ्यां हरिभ्यः नसि नसोश्च एङ्गो नसि नसोरिति पूर्वरूप में एकादेशः हरेः हर्यो हरिणाम् अच्छघे इदुद्भयाम् उत्तरस्य नेरौद्घेरच्च हरौ हरिस्य एवं कव्यादयः अनङ्गसौ सख्युरङ्गस्य अनङ्गादेशो सम्बुद्धौ सौ अलोऽन्त्यात् पूर्व उपधा अन्त्यादलः पूर्ववर्ण उपधा संज्ञः सर्वनामस्थाने च सम्बुद्धौ नान्तस्योपधाया दीर्घो सम्बुद्धौ सर्वनामस्थाने अप्रत्यय एकाल प्रत्ययः एकाल प्रत्ययो यासो प्रक्त संज्ञा स्यात् हलन्याभ्यो दीर्घात् सुतिस्य प्रक्तं हल हलन्तात् परं दीर्घौ यौञ्ञापो तदन्तात् च परं सुतिसित्येतत् प्रक्तं हल लुप्यते न लोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत्पदं तदन्तस्य नस्य लोपः सखा सख्युरसम्बुद्धौ सख्युरङ्गात् परं सम्बुद्धिवर्गं सर्वनामस्थानं मृद्वत् स्यात् अचोणिति अजन्ताङ्गस्य वृद्धिरिति च परे सखायौ सखायः हे सखे सखायं सखायो सखीन सख्या सख्ये खेत्यात् परस्य खिति शब्दाभ्यां खीति शब्दाभ्यां कृतियणादेशाभ्यां परस्य नस नसोरत उः सख्युः औत इतः परस्य नेरौत् सख्यो शेषं हरिवत पति समास एव घी संज्ञा पत्युः पत्यो शेषं हरिवत समासे तु भूपतये गति शब्दो नित्यं बहुवचनान्तः बहुगणवतु डति संख्या डति च डत्यन्ता संख्या डति च डत्यन्ता संख्या षट् संज्ञा स्यात् षड्भ्यो लुक जससोः प्रत्ययस्य लुक्सुलोलुपः लुक्सुलोलुप्शुद्धैः कृतं प्रत्ययादर्शनं क्रमात् तत्संज्ञं स्यात् प्रत्ययलोपे प्रत्ययलक्षणं प्रत्यये लुप्ते तदाश्रितं कार्यं स्यात् इति यश्चेति गुणे प्राप्ते वृद्ध्यौ इति यश्चेति गुणे प्राप्ते न लुमताङ्गस्य लुमता शब्देन लुप्ते तन्निमित्तं कार्यं न स्यात् कति कतिभिः कतिभ्यः कतीनां कतिषु युष्मदस्मद षट् संज्ञकास्त्रिषु स्वरूपाः त्रिशब्दो नित्यं बहुवचनान्तः त्रयः त्रीन् त्रिभिः त्रिभ्यः
त्रयस्त्रयः त्रयादेशः स्यादां त्रयाणां त्रिसगौडत्वेऽपि प्रेत्रयाणाम् तदादीनामः एषामकारो विभक्तौ द्विपर्यन्तानाम् एवेष्टिः द्वाभ्यां द्वयोः पातिलोकम् इति पपीः सूर्यः दीर्घाजसि च पप्यौ पप्यः ये पपी पपीं पपीन पप्या पपीभ्यां पपीभिः पप्ये पपीभ्यः पप्या पप्यो दीर्घत्वान्नुट पप्यां नौतु सवर्ण दीर्घा पपी पप्यो पपीसु एवं वात प्रम्यादयः बहव्यः श्रेयस्य यस्य सा बहुश्रेयसी यो स्त्रियाख्यो नदी ईदूदन्तौ नित्य स्त्रीलिंगो नदी संज्ञो स्तः प्रथमलिंग ग्रहणं च पूर्वं स्त्रियाख्यस्योपसर्जनत्वेऽपि नदीत्वं वक्तव्यम् इत्यर्थः अम्बार्थं नद्योर्हरस्वः सम्बुद्धौ ये बहुश्रेयसी आडनद्याः नद्यन्तात् परेषां नितामाडागमः आटश्च आटोजि परे वृद्धिरेकादेशः बहुश्रेयस्याः बहुश्रेयसीनां नेरां नद्यां नेभ्यः नद्यन्तादावन्तान्नि शब्दा च परस्य नेरां बहुश्रेयस्यां शेषं पपीवत अग्न्यन्तत्वान् सुलोपः अतिलक्ष्मीः शेषं बहुश्रेयसीवत् प्रधीः अच इष्णु धातु भ्रुवां योर्यङ्गुवङ्गौ इष्णु प्रत्यान्तस्य वर्णो वर्णान्तस्य धातोर्भ्रु इत्यस्य चाङ्गस्य यङ्गुवङ्गोस्तो यादौ प्रत्यये परे इति प्राप्ते एरनेकाचो संयोग पूर्वस्य धात्वैव संयोग पूर्वो न भवति या इवर्णस्तदन्तो यो धातुस्तदन्तस्य नेकाचोऽङ्गस्य यणजादौ प्रत्यये प्रध्यौ प्रध्या प्रध्यं प्रध्यौ प्रध्या प्रध्यशेषं पपीवत एवं ग्रामणी हिनौतु ग्रामण्याम् अनेकाचः किन्निः अमिषश्चा प्रत्वादियं नियम नेराम्नियाम् असंयोग पूर्वस्य किं सुस्त्रियो व्यवक्रियो गतिश्च प्रादयः क्रियायोगे गतिसंज्ञाः स्युः गतिकारकेतर पूर्वपदस्य अन्यस्यते शुद्धधियोः न भूसुधियोः एतयोरचि सुपीर्ण सुधियो सुधिय इत्यादि सुखमिच्छतीति सुखीः सुतीः सुख्यो सुत्युः शेषं प्रधिवत् शम्भुररिवत् एवं भान्वादयः त्रिजवत् क्रोष्टुः असंबद्धो सर्वनाम स्थाने परे क्रोष्टुः शब्दस्य स्थाने क्रोष्ट्री शब्दः प्रयोक्तव्यम् इत्यर्थः ऋतोनि सर्वनाम स्थानयोः ऋतोऽङ्गस्य गुणो नो सर्वनाम स्थाने च इति प्राप्ते ऋदुसनस पुरुदंसो अनेहसां च ऋदन्तानाम् उसनसादीनां चानं स्यात् सम्बुद्धौ सौ एघरस्व अवत्रिन त्रिचर्स्वस्त्रिनप्त्रिनेष्टितोष्टि छत्रि होत्रि पोत्रि प्रशास्त्रीणाम् अवादीनाम् उपधाय दीर्घो सम्बुद्धौ सर्वनाम स्थाने क्रोष्टा क्रोष्टारो क्रोष्टारः क्रोष्टून विभाषा तृतीयादिष्वचि अजादिषु तृतीयादिषु क्रोष्टूर्वा त्रिजवत् क्रोष्ट्रा क्रोष्ट्रे ऋत उत ऋतो नसिनसोरति उदेकादेशः रपरः रेफात् संयोग उदेकादेशः रपरः ऋतो रात्सस्य रेफात् संयोगान्तस्य सस्यैव लोपो नान्यस्यरस्य विसर्गः क्रोष्टुः क्रोष्ट्रो नुमचिरित्रिजवद्भावेभ्यो नुट पूर्व विप्रतिषेधेन क्रोष्टूनां क्रोष्टरि पक्षे हलादौ च शम्भुवतु हुहुम् इत्यादि अतिचमु शब्दे तु नदीकार्यं विशेषः हे अतिचमु अतिचम्बै अतिचम्बाः अतिचमूनां खलपूः ओह सुपि धातोवयो संयोग पूर्वो न भवति या वर्णस्तदन्तो यो धातुस्तदन्तस्य अन्यकाचोऽङ्गस्य स्यात् सुपि खल्पो खल्पः एवं सुल्वादयः सुभुः सुभुवः वर्षाभुः वर्षाभ्वश्च अस्य यण स्यादति सुपि वर्षाभुवः इत्यादि दृन्भूः दृन्कर पुनः पूर्वस्य भुवो यण वक्तव्यः दृन्भुवो एवं करभूः धाता हे धाता धातारौ धातारः रीवर्णान्न षडत्वं वाच्यं धातॄणाम् एवं नपत्रादयः नपत्रादिग्रहणं व्युत्पत्तिपक्षे नियमार्थं तेनेह नापिता पितरौ पितरः शेषं धात्रीवत् एवं जामात्रादयः नानरौ नृ च अस्य नामिवा दीर्घः नृणां गोतोडिति ओकाराद्वैतं सर्वनामस्थानं डिद्वत् गौ गौ गावौ गावः औतों ससोः ओतों ससोरचि आकार एकादेशः गां गावौ गा गवे गोः इत्यादि रायो हलि अस्याकारादेशो हलि विभक्तौ राह रायो रायः राभ्याम् इत्यादि ग्लौ ग्लावौ ग्लावः प्लवभ्याम् इत्यादि इति अजन्त पुल्लिङ्गाः अथ अजन्त स्त्रीलिङ्गाः रमा औङ् आपः आबन्तादङ्गात् परस्योङ्गः स्यात् औङ्गित्योकार विभक्तेः संज्ञा रमे रमाः सम्बुद्धौ च आप एकारः स्यात् सम्बुद्धौ एङ्घरस्वादिति सम्बुद्धिलोपः हे रमे हे रमाः रमां रमे रमाः
आंगी चापः आंगी ओसि चाप एकारः रमया रमाभ्यां रमाभिः याडापः आपोंगितो याट वृद्धि रमायै रमाभ्यां रमाभ्यः रमायाः रमयोः रमाणां रमायां रमासु एवं दुर्गाम्बिकादयः सर्वनाम्ना स्याढ्रस्वश्च आबन्तात् सर्वनाम्नो नितः स्यात् स्यादापस्य ह्रस्वः सर्वस्य सर्वस्याः सर्वासां सर्वस्यां शेषं रमावत एवं विश्वादय आबन्ताः विभाषादिक समासे बहुव्रीहौ सर्वनामता वा उत्तरपूर्वस्य उत्तरपूर्वाय तिस्येति वा सर्वनाम संज्ञा द्वितीयस्य द्वितीयायै एवं तृतीयाम्बार्थेति ह्रस्वः हे अम्ब हे अक हे अल्ल जरा जरसव इत्यादि पक्षे रमावत गोपाः विश्वपावत मतिः मत्याः निति ह्रस्वश्च यंग वंग स्थानो स्त्री शब्द भिन्नो नित्य स्त्रीलिंगादि दूतौ ह्रस्वौ चे वरडौ स्त्रियां वा निधि संज्ञौ स्तो निति मत्ते मते मत्याः मतेः इदुभ्यां नदी संज्ञकाभ्यां परस्नेरां से संहरिवत एवं बुद्ध्यादयः त्रिचतुरो स्त्रियां तिस्त्री चतस्त्री स्त्रीलिंगयोरितौ स्तो विभक्तौ अचिररितः तिस्री चतस्री एतयोररिकारस्य रेफादेशः स्यादचि गुणदीर्घोत्वानां पवादः तिस्रः तिस्रिभ्यः आमिनुट न तिस्री चतस्री एतयोर्नाम दीर्घो न तिस्रीणां तिस्रिषु द्वे द्वाभ्यां द्वयोः गौर्यः हे गौर्यै इत्यादि एवं नद्यादयः लक्ष्मी शेषं गौरीवत एवं तरीतन्त्रयादयः स्त्रियाः अस्येयं स्यात् जादौ परे स्त्रियाः अस्येयं स्यात् जादौ परे स्त्रियः वाम ससोः अमिषश्च स्त्रिया इयं वा स्यात् स्त्रियं स्त्रियाः परत्वान्नुट स्त्रीणां स्त्रीषु श्रियौ श्रियः नयंगवंगस्थानावस्त्री यंगवंगो स्थितिरियोस्ताविदूतो नदी संज्ञो नास्तो नातु स्त्री हे श्रियाः श्रियः वामे यंगवंगस्थानो स्त्रियाख्यो यु आमि वा नदी संज्ञो स्तो नातु स्त्री श्रियां श्रियां धेनुर्मतिवत स्त्रियांच स्त्रीवाची क्रोष्टु शब्दस्त्रिजन्तवद्रूपं लभते ऋण्येभ्यो नेप ऋदन्तेभ्यो नान्तेभ्यश्च स्त्रियां नीप क्रोष्ट्री गौरीवत भ्रूः श्रीवत स्वयंभूः पुंवत नाषट्सहस्रादिभ्यः नीपटापो नास्तः सुसातिस्रश्च तस्रश्च नानान्दादुहिता तथा याता मातेति सप्तैषुत्सरादै उदाहृताः स्वसा ससारो माता पितृवत्ससी मातृः देवर्गीवत राः पुंवत नोर्गलौवत इति अजन्त स्त्रीलिंगाः अथ अजन्त नपुंसकलिंगाः अतोंगात क्लीवात् समोरम अमिपूर्वः ज्ञानम् एंघरस्वादिति हल्लोपः हे ज्ञान नपुंसकाच्च क्लीवादोंगासि स्यात् भासंज्ञायाम यस्येति च ईकारे तद्धिते च परे भस्ये वर्णावर्णयोर्लोपः इत्यल्लोपे प्राप्ते अंभाष्यां प्रतिषेधो वाच्यः ज्ञाने जससोऽसि क्लीवादनयोः सि स्यात् सि सर्वनामस्थानं सि इत्येतदुक्त संज्ञं स्यात् नपुंसकस्य झलचः झलन्तस्य अजन्तस्य च क्लीवस्य नो स्यात् सर्वनामस्थाने मिदचोन्त्यात् परः अचां मध्ये योन्त्यस्तस्मात् परस्तस्य वान्तावयवो मिथ्यात् उपधा दीर्घः ज्ञानानि पुनस्तद्वत्सेषं पुंवत एवं धन्वनफलादयः अद्दटरादिभ्यः पञ्चभ्यः एभ्यः क्लीवेभ्यः समोरादादेशः स्यात् टेः दितिभस्य टेर्लोपः कतरत् कतरे कतराणि हे कतरत् शेषं पुंवत एवं कतमत इतरत् अन्यतरत् अन्यतमस्य तन्यतम् अमित्येव एकतरात् प्रतिषेधो वक्तव्यः एकतरम् हर्षो नपुंसके प्रातिपदिकस्य अजन्तस्येतेव श्रीपं ज्ञानवत समोर्नपुंसकात् लुग् स्यात् वारि इकोच विभक्तौ इगन्तस्य क्लीवस्य नुमच विभक्तौ वारिणी वारीणि नालुतेत्यस्य नित्यत्वात् पक्षे संबुद्धिनिमित्तो गुणः हे वारे हे वारी घेर्नितीति गुणे प्राप्ते वृद्ध्यो तु त्रिजवद्भावगुणेभ्यो नुं पूर्वविप्रतिषेधेन वारिणे वारिणः वारिणो नुं चिरेतिन्तु वारिणां वारिणि हलादौ हरिवति अस्थिदधिशक्त्यक्षणाम् अनङ्गुदात्तः एषाम् अनङ्गस्याट्टादावचि अल्लोपो नः अङ्गावयवो सर्वनामस्थाने जादिस्वादिपरो यो न तस्याकारस्य लोपः दध्ना दध्ने दध्नः दध्नः दध्नो दध्नोः
विभासाङ्गस्योः अङ्गावयवो सर्वनामस्थाने जादिस्वादिपरो यो न तस्याकारस्य लोपो वा स्यात् निस्योः परयोः दध्नि दधनिसे संवारिवत एवमस्ति सख्यक्षि सुधि सुधिनि सुधीनि हे सुधे तृतीयादिषु भाषित पुंसकं पुंमदगालवस्य प्रवृत्तिनिमित्तैके भाषित पुंसकम् इगन्तं क्लीबं पुंमद्वाटादावचि सुधिया सुधिनेत्यादि मधु मधुनि मधूनि हे मधु सुलु सुलुनि सुलूनि सुलुनेत्यादि धातृ धातृणि धात्रीणि हे धातः हे धात्री धातॄणाम् एवं ज्ञात्रादयः एच इघ्रस्वादेशे आदिस्यमानेषु ह्रस्वेषु एच इयेव स्यात् प्रदिनि इत्यादि प्ररिणि प्ररिणा एकदेश विकृतमनन्यवत प्रराभ्यां प्ररीणां सुनुनि सुनुनेत्यादि इति अजन्तनपुंसकलिङ्गाः। धन्यवाद।